श्री गुरुभ्यो नमः हरिः ॐ। श्रीमद् भागवतम कैंटो टू द कॉस्मिक मैनिफेस्टेशन चैप्टर वन द फर्स्ट स्टेप इन गॉड रियलाइजेशन। भगवते वासुदेवाय श्रीशुक उवाच वरीयान् एष ते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मत पुंसां श्रोतव्यादिषु यः परः श्रोतव्याधीनिराजेन्द्र नृणां सन्ति सहस्रशः अपश्यताम् आत्मतत्त्वं गृहेषु गृहमेदिनां निद्रया ह्रियते नक्तं व्यवायेन च वापयः दिवा चार्ते हया राजन् कुटुम्बवरणेन वा देहापत्यकलत्रादेष् वात्मसंज्ञेष्व सत्स्वपि धेषां प्रमत्तो निदनं पश्यन् अपि न पश्यति तस्मात् भारत सर्वात्मा भगवान् ईश्वरो हरिः श्रोतव्यकीर्तितव्यश्च स्मर्तव्यश्चेच्च तापयम् एतावान् साङ्ख्ययोगाभ्याम् स्वधर्मपरिनिष्ठया जन्मलाभपरपुंसाम् अन्ते नारायणस्मृतिः प्रायेण मुनयो राजन् निवृत्ता विदिशेततः नैर्गुण्यस्तारमन्ते स्म गुणानुकतने हरेः इदं भागवतं नाम पुराणं ब्रह्मसम्मितम् अतीतवान् द्वापरादौ पितुर्द्वैपायनादहम् परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेताराजर्षे आज्ञानं यद् अधीतवान् तदहं तेऽपि दास्यामि महापौरुषिकोपवान् यस्य श्रद्दताम् आशु स्यान्मुकुन्दे मतिः सति एतन्निर्विद्यमानानाम् इच्छताम् अकुतोपयम् योगिनां नृपनिर्णीतम् हरेर्नामानुकीर्तनम् किं प्रमत्तस्य बहुभिः परोक्षैर्हायनैर्इह परं मुहूर्तं विदितं घटते श्रेयसे यतः खट्वान्गो नाम राजर्षिर् ज्ञात्वे यत्ताम् इहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवान् अभयं हरिम् तवाप्ये तर्हि कौरव्य सप्ताहं जीवितावधिः उपकल्पय तत्सर्वं तावद्यत्साम्परायिकम्
अन्तकाले तु पुरुष आगते गत सात्वसः छिन्द्यात् असङ्गशस्त्रेण स्पृहां देहेनु ये च तम् गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत्कल्पितासने अभ्यसेन्मनसा शुद्धम् त्रिवृद्ब्रह्मक्षरम् परम् मनो यच्छेज्जितश्वासो ब्रह्म बीजम् अविस्मरन् नियच्छेद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः मन कर्मभिराक्षिप्तम् शुभार्ते धारयेत् धिया तत्रैकावयवम् ध्यायेद् अव्युच्छिन्नेन चेतसा मनो निर्विषयम् युक्त्वा ततः किञ्चन न स्मरेत् पदम् तत्परमम् विष्णोर्मनो यत्र प्रसीदति रजस्थमोऽप्याम् आक्षिप्तम् विमूढम् मन आत्मनः यच्छेद्दारणया धीरो हन्ति या तत्कृतम् मलम् यस्याम् सन्धार्यमाणायाम् योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रयम् भद्रमीक्षतः राजोवाच यता सन्धार्यते ब्रह्मन् तारणायत्र सम्मता यादृशी बाहरेत् आशु पुरुषस्य मनोमलम् श्रीशुक उवाच जितासनो जितश्वासो जितसङ्घो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेत् धिया विशेषस्तस्य देहोऽयम् स्थविष्टश्च स्थवीयसाम् यत्रेदम् यज्यते विश्वम् भूतम् भव्यम् भवच्च सत् अण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजपुरुषो योऽसौ भगवान् धारणाश्रयः पातालम् एतस्य हि पादमूलम् पटन्ति पार्ष्णिप्रपदे रसातलम् महातलम् विश्वसृजोतगुल्फौ तलातलम् वै पुरुषस्य झङ्गे द्वेजानुनीसुतलम् विश्वमूर्धेर् ऊरुद्वयम् वितलम् चातलम् च महीतलम् तज्जगनम् महीपथे नभस्तलम् नाभिसरो गृणन्ति उरस्तलम् ज्योतिरनीकमस्य ग्रीवामहर्वदनम् वैजनोऽस्य तपोवराटीम् विदुरादिपुंसः सत्यम् तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरुस्राः कर्णौ दिशश्रोत्रममुष्यशब्दः नासत्यधस्रौ परमस्य नासे ग्राणोऽस्य गन्धो मुखमग्निरिद्धः द्यौरक्षिणी चक्षुरभूत्पथङ्गः पक्ष्माणि विष्णोर्अहनी उभे च
तद्ब्रू विजृंब परमेष्टिधिष्ण्यम् आपोस्यतालूरसयेव जिह्वा छन्दांस्यनन्तस्य शिरो गृणन्ति धंष्ट्रायमस्नेहकलाद्विजानी हासो जनोन्मादखरी च माया धुरन्तसर्गो यदपाङ्गमोक्षः व्रीढोत्तरौष्टो धर एव लोभो धर्मस्तनो धर्मपतोऽस्य पृष्ठम् कस्तस्य मेत्रं वृषणौ च मित्रौ कुक्षिः समुद्रा गिरयोस्ति सङ्गाः नद्योऽस्य नाड्योततनूरुहाणि महीरुहा विश्वतनोर्नृपेन्द्र अनन्तवीर्यश्वसितं मातरिष्वा घतिर्वयकर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्यां कुरुवर्य भुम्नः अव्यक्तमाहुर्हृदयं मनश्च सचन्द्रमा सर्वविकारकोशः विज्ञानशक्तिं महिमामनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वाश्वतर्युष्ट्रगजानकानि सर्वे मृगा पशवश्रोणिधेशे वयांसि तद्व्याकरणं विचित्रम् मनुर्मनीषा मनुजो निवासः गन्धर्वविद्यादरचारणाप्सरः स्वरस्मृतिरसुरानीकवीर्यः ब्रह्माननं क्षत्रभुजो महात्मा विड्मूरुरङ्घ्रिश्रितकृष्णवर्णः नानाविदाबीज्यघणोपपन्नो द्रव्यात्मकखर्मवितानयोगः इयान् असा विश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्दार्यतेऽस्मिन् वपुषि स्तविष्ठे मनस्वबुद्ध्या न यतोऽस्ति किञ्चित् स सर्वतीवृत्यनुभूत सर्व आत्मा यता स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेथ नान्यत्र सज्जेद्यत आत्मपातः हरिः ॐ तत्सत्।